ज्वालाय नमः महाप्रभवे नमः नीलाक्षाय नमः सहस्राक्षाय नमः चन्द्रवीक्षाय नमः नामनाय नमः महासंस्कृताय नमः रात्नाय नमः गण्डकोपिने नमः नाथाय नमः हिरण्यकष्टुत्वन्तिने नमः दैत्यदानो गञ्जनाय नमः गुणवत्राय नमः महावत्राय नमः भद्रकाय नमः सुभद्रकाय नमः करालाय नमः దండం పెట్టు దండం పెట్టు అప్పుడే చేసినామమ్మా నేను అట్లా అమ్మమ్మ अधोक्षजाय नमः मत्सराय नमः सर्वाय नमः परमालिने नमः परप्रदाय नमः विश्वम्भराय नमः मत्सराय नमः प्रज्ञाय नमः श्रीविष्णवे नमः पुरुषोत्तमाय नमः नरकास्त्राय नमः नरकाय नमः सूर्यज्योतिषे नमः सुरेश्वराय नमः सहस्रबाहवे नमः सर्वज्ञाय नमः सर्वज्ञाय